श्रीमन्नारायणीयम् इरवैदौ दशकं श्रीनृसिंहावतारवर्णनमु स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् जगदण्डकुण्डकुहरो घोरस्तवाद्भूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतम् कम्पः कश्चन सम्पपातचलितोऽप्यम्भोजभुर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणि स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं किं भीषणमेतदद्भुतमिति युद्भ्रान्तचित् ते सुरे विस्फूर्जद्धवलोऽग्ररोमविकसद् वर्ष्मा समाजृम्भथाः स्वर्णसवर्णघूर्णदधिरूक्षाक्षं सटाकेसरप्रोत्कम्प प्रनिकुम्भिताम्बरमहो जीयातवेदं वपुः व्याप्तव्याप्तमहादरीसखमुखं खड्गोग्रवल्गन्महाजिह्वानिर्गम दृश्यमानसु महादं श्रयुगोढामरम् उत्सर्वद्वलिभङ्गभीषणहनुम् अस्वस्थवीयस्तर्ग्रीवं पीवरदोषतोद्घतनखक्रूरांशु दूरोल्भणं व्योमोलङ्घिकनाघनोपमघनप्रध्वाननिर्धावितस्पर्धालुप्रकरं नमामि भवतः सन्नारसिंहं वपुः नूनं विष्णुरयं निहन्युमुमिति भ्रामध्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तमधृथा दोर्भ्यां पृथुभ्याममुं वीरो निर्गतितोऽतः खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो भ्राम्यन्तं दितिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारे तोरुयुगे निपात्य उत्याय पक्षो भुवि निर्बिन्दन्नधिगर्भनिर्भरगल द्रक्ताम्बुबद्धोऽस्वं पायं पायमुदैरयो बहु जगत्संहारिसिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरि सिक्तोन्नमद्वर्ष्मिणि प्रत्युत्पत्त्य समस्तदैत्यपटलिं चाखाद्यमाने त्वयि बुद्धिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्खचरं चराचरमहो धुस्तामवस्तां दधौ तावन्मांसवपाकराळवपुषं घोरान्त्रमालाधरं त्वामध्ये सभमिद्धरोषमुषितम् दुर्वारगुर्वारवम् अभ्येतुं न शशाकः कोऽपि भुवने दूरे स्थिता भीरवः सर्वे सर्वविरिञ्चिवासनमुखाः प्रत्येकमुस्तोषत भूयो प्रक्षतरोषधाम्नि भवति ब्रह्मज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्निसमधाः स्तोत्रैरथोद्घायतः तस्या कामधियोऽपि ते निथवरं लोकाय चानुग्रहम् एवं नाटीतरौद्रचेष्टितविभो श्रीतापनीयाभिधा श्रुत्यन्तस्फुटगीतसर्वमहिमन्नत्यन्तशुद्धा कृते तत्ताधृङ्गिकलोत्तमं पुनरहो कस्त्वां परोल्लङ्घयेत् प्रह्लादप्रियहे मरुत्पुरपते सर्वा मया पाहि माम् प्रह्लादप्रियहे मरुत्पुरपते सर्वा मयात् पाहि मां प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम् सर्वामयात आनन्दचिन्मयिने शरणं श्रीगुरुवायुरप्पने शरणं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं நரிம்மீணம் பதிரம் மருத்துமத்தமியம் ஷீ நூ அவத்தரவர்ணனமு அனு இரவதி ஐதவா சப்மஸ்கரி சாப் நாராயண நாராயணோவிந்தீமாராயண நாராயணவிந்த நாராயண நாராயணோவிந்த லக்ஷிநாராயண நாராயணோவி